नमः। ॐ कालभैरवाय नमः। ॐ कालभैरवाय विद्महे महाकालाय धीमहि तन्नो भैरव प्रचोदयात्। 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 ॐ ह्रीं वटुकाय आपदुद्धारणाय कुरु कुरु वटुकाय ह्रीं। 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 ॐ ह्रीं वटुकाय आपदुद्धारणाय कुरु कुरु वटुकाय ह्रीं।
कालिकायै नमः ॐ क्रीं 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 कालिकायै नमः ॐ शं शनैश्चराय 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 नमः ॐ कालभैरवाय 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 नमः ॐ कालभैरव देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्धदायकं त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। मुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकविग्रहं निक्वणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुका प्रभाभिरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे।
సంతతిం దృష్టిపాత నష్ట పాపజాలముగ్రశాసనం అష్టసిద్ధిదాయకం కపాలమాలికాధరం కాశికాపురాధినాథ కాలభైరవం భజే భూతసంఘనాయకం విశాలకీర్తిదాయకం కాశీవాసి లోక పుణ్య పాపశోధకం విభుం నీతిమార్గకోవిదం పురాతనం జగత్పతిం కాశికాపురాధినాథ కాలభైరవం భజే కాలభైరవాష్టకం పతంతి ఏ మనోహరం జ్ఞానముక్తిసాధనం విచిత్రపుణ్యవర్ధనం శోకమోహలోభదైన్యపోపతాపనాశనం తే ప్రయాంతి కాలభైరవాంగ్రి సన్నిధిం ధ్రువం इति श्रीमत्परमहंसपरिव्राजकाचर्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवदकृतौ श्रीकालभैरवाष्टकम् సంపూర్ణం ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహా ఓం హ్రీం బటుకాయ
आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय तीक्ष्णदंष्ट्रकालभैरवाष्टकम् यं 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 यक्षरूपं दश दिशि विदितं भूमिकम्पायमानं
संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बम् दं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं कराळं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकराळं घं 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 घोषघोषं घ घ घ घ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृक धृक धृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं ललितं दीर्घजिह्वाकराळं धूम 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं कराळं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलिताचालितं भूमिचक्रं मम मम मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं शं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं किलिकिलिकिलितं बालकेळिप्रधानम् अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खड्गभेदं विषममृतमयं कालकालं करालं शं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं हौंकारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 शयानुं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटाभं धवं धाग्रहस्तं तं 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 तरनरदं तं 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 तरनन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 न
टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं बुं बुं भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभयहरणं डाकिनी शाकिनीना नश्येद्धि व्याघ्रसर्पौ हुतवः सलिले राज्यशंसस्य शून्यं सर्वानश्यन्ति दूरं विपद इति वृषं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षाण्मासं यः पठेन्नर स याति परमं स्थानं यत्प्रदेवो महेश्वर सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाभ्यधरं देवं भैरवं प्रणमाम्यहं नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं
नाशिकाक्षेत्रपालम् इति तीक्ष्णदंष्ट्रकालभैरव अष्टकम्। श्रीभैरव उवाच देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवम् म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महावायुजलेषु च शृङ्गिमकरवज्रेषु ज्वरादिव्याधिवह्निषु। श्रीदेव्युवाच कथयामि शृणु प्राज्ञभटोऽस्तु कवचं शुभम् गोपनीयं प्रयत्नेन मातृजारोपमं यथा तस्य ध्यानं त्रिधा प्रोक्तं सात्विकादिप्रभेदतः सात्विकं राजसं चैव तामसं देव तच्छृणु। ध्यानं वन्दे बालं स्फटिकसदृशं कुण्डलोद्भासि वक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराद्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गौदधानम् उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गरागस्रजं स्मेरास्यं वरदं कपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणशतं शीतांशुचूडोज्ज्वलं बन्धुकारुणवाससंभयहरं देवं सदा भावये। ध्यायेन्नीलाद्रिकान्तं शशिशकलधरं मुण्डमालं महेशं दिग्वस्त्रं पिङ्गकेशं डमरुमधसृणिं खड्गशूलाभयानि नागं घण्टां कपालं करसरसिरुहैर्विभ्रतं भीमदंष्ट्रं सर्पाकल्पं त्रिनेत्रं मणिमयविलसत्किङ्किणीनूपुराद्यम्। अस्य वटुकभैरवकवचस्य महाकाल ऋषिरनुष्टुप् छन्दः श्रीवटुकभैरवो देवतापं बीजं ह्रीं शक्तिरापदुद्धारणायेति कीलकं मम सर्वाभीष्टसिद्ध्यर्थे विनियोगः। कवचम् ॐ शिरो मे भैरवः पातु ललाटं भीषणस्तथा नेत्रे च भूतहननः सारमेयानुगो भ्रुवौ भूतनाथश्च मे कर्णौ कपोलौ प्रेतवाहनः नासापुटौ तथोष्ठौ च भस्माङ्गः सर्वभूषणः भीषणास्यो ममास्यं च शक्तिहस्तो गलं मम स्कन्धौ दैत्यरिपुः पातु बाहु अतुलविक्रमः पाणिकपालिने पातु मुण्डमालाधरो हृदं वक्षस्थलं तथा शान्तः कामचारी स्तरं मम उदरं च समेतुष्टः क्षेत्रेश पार्श्वतस्तथा क्षेत्रपालपृष्ठदेशं क्षेत्राख्यो नाभितस्तथा कटिं पापौघनाशश्च वटुको लिङ्गदेशकम् उदं रक्षाकरः पातु ऊरू रक्षाकरः सदा जानू च घुर्घुरारावो जङ्घे रक्षतु रक्तपः गुल्फौ च पादुका सिद्धः पादपृष्ठं सुरेश्वरः आपादमस्तकं चैव आपदुद्धारणस्तथा सहस्रारे महापद्मे कर्पूरधवलो गुरुः पातु मां गटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मे दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु मामुन्मत्तस्तु पश्चिमे वायव्यां मे कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातुत्तरस्यां दिशि सर्वदा संहार भैरवः पातु दिश्यैशान्यं महेश्वरः ऊर्ध्वे पातु विधाता वै पाताले नन्दिको विभु
सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदे प्रीतो प्रीतो रडेन् घोरे क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजम् छायामार्ताण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहार वर्णाञ्जनमे चकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय कुराय शुद्धबुद्धिप्रदायने ययेभिर्नामभिस्तौति तस्य तुष्टा भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते
ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपीं चतुर्भुजां ललज्जिह्वा पूर्णचन्द्रनिभानना नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणी नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां
ललज्जिह्वा पूर्णचन्द्रनिभानना नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणी नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदना दंष्ट्रालीं घोररूपिणी अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवी मुण्डमाला विभूषणा ध्यायेत् कालीं महामाया त्रिनेत्रां बहुरूपिणी चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभानना नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणी नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणी अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवी मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणी चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभानना नीलोत्पलदलश्यामा शत्रुसङ्घ ॐ कालभैरवाय नमः। ॐ कालभैरवाय नमः। ॐ कालभैरवाय नमः। ॐ कालभैरवाय नमः। ॐ कालभैरवाय विद्महे महाकालाय धीमहि तन्नो भैरव प्रचोदयात्। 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 ॐ कालभैरवाय
भैरवाय विद्महे महाकालाय धीमहि तन्नो भैरव प्रचोदयात्। ॐ कालभैरवाय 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 विद्महे महाकालाय धीमहि तन्नो भैरव प्रचोदयात्। ॐ ह्रीं वटुकाय आपदुद्धारणाय कुरु कुरु वटुकाय ह्रीं। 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 ॐ ह्रीं कालिकायै नमः। ॐ क्रीं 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 कालिकायै नमः। ॐ शं शनैश्चराय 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 नमः। ॐ कालभैरवाय नमः। ॐ कालभैरवाय नमः। ॐ
దేవరాజసేవ్యమాన పావనాంఘ్రిపంకజం వ్యాళయజ్ఞసూత్రమిందుశేఖరం కృపాకరం నారదాదియోగి బృందవందితం దిగంబరం కాశికాపురాధినాథ కాలభైరవం భజే కోటి భాస్వరం భవబ్ధితారకం పరం నీలకంఠమీప్సితార్థదాయకం త్రిలోచనం కాలకాలమంబుజాక్షమక్షశూలమక్షరం కాశికాపురాధినాథ కాలభైరవం భజే శూలటంకపాశదండపాణిమాదికారణం శ్యామకాయమాదిదేవమక్షరం నిరామయం భీమవిక్రమం ప్రభుం విచిత్రతాండవప్రియం కాశికాపురాధినాథ కాలభైరవం భజే ముక్తిదాయకం ప్రశస్తచారు విగ్రహం భక్తవత్సలం స్థిరం సమస్తలోక విగ్రహం నిక్వణన్మనోజ్ఞ హేమ కింకిణీల సత్కటిం కాశికాపురాధినాథ కాలభైరవం భజే ధర్మసేతుపాలకం త్వధర్మ మార్గనాశకం కర్మపాశమోచకం సుశర్మదాయకం విభుం స్వర్ణవర్ణకేశపాశోభితాంగమండలం కాశికాపురాధినాథ కాలభైరవం భజే రత్నపాదుకా ప్రభాభిరామపాదయుగ్మకం నిత్యమద్వితీయమిష్టదైవతం నిరంజనం మృత్యుదర్పనాశనం करालदंष्ट्रमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजोण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे भूतसंघनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पतन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहलोभदैन्यपोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रि सन्निधिं ध्रुवम् इति श्रीमत्परमहंसपरिव्राजकाचर्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवदकृतौ श्रीकालभैरवाष्टकम् सम्पूर्णम् बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा।
आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय कुरु कुरु बटुकाय ह्रीं स्वाहा ॐ ह्रीं बटुकाय आपदुद्धरणाय
కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బట్టుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ కురు కురు బటుకాయ హ్రీం స్వాహ ఓం హ్రీం బటుకాయ ఆపదుద్ధరణాయ తీక్ష్ణదంష్ట్రకాలభైరవాష్టకం యం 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 యక్షరూపం దశ దిశి విదితం భూమికంపాయమానం సంహారమూర్తిం శిరముకుటజటాశేఖరం చంద్రబింబం దం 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 దీర్ఘకాయం వికృతనఖముఖం చోర్ధ్వరోమం కరాళం పం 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 పాపనాశం ప్రణమత సతతం భైరవం క్షేత్రపాలం రం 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 రక్తవర్ణం కటికటితతనుం తీక్ష్ణదంష్ట్రాకరాళం ఖం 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 ఘోషఘోషం ఖ ఖ ఖ ఘటితం ఘర్జరం ఘోరనాదం కం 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 కాలపాశం ధృక ధృక ధృకితం జ్వాలితం కామదాహం తం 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 దివ్యదేహం ప్రణమత సతతం భైరవం క్షేత్రపాలం లం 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 వదంతం లలితం దీర్ఘజిహ్వాకరాళం ధూం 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 ధూమ్రవర్ణం స్ఫుటవికటముఖం భాస్కరం భీమరూపం రుం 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 రుండమాలం రవితమనియతం తామ్రనేత్రం కరాళం నం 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 నగ్నభూషం ప్రణమత సతతం భైరవం క్షేత్రపాలం వం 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 వాయువేగం నతజన సదయం బ్రహ్మసారం పరంతం ఖం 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 ఖడ్గహస్తం త్రిభువన విలయం భాస్కరం భీమరూపం చం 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 చలిత్వా చల చల చలితాచాలితం భూమిచక్రం మం మం మాయిరూపం ప్రణమత సతతం భైరవం క్షేత్రపాలం శం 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 శంఖహస్తం శశికరధవళం మోక్ష సంపూర్ణ తేజం మహాంతం కులమకులకులం మంత్రగుప్తం సునిత్యం యం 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 భూతనాథం కిలి కిలి కిలితం బాలకేళి ప్రధానం అంతరిక్షం ప్రణమత సతతం భైరవం క్షేత్రపాలం ఖం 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 ఖడ్గభేదం విషమమృతమయం కాలకాలం కరాళం శం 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 క్షిప్రవేగం దహ దహ దహనం తప్త సందీప్యమానం హౌం హౌం హౌంకారనాదం ప్రకటితగహనం గర్జితైర్భూమికంపం వం వం వం
बाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं शयानुं हसितकलहकं मुक्तयोगाट्टहासं नेत्ररूपं शिरमुकुटजटाभं धवं धाग्रहस्तं तं तरनरदं तं टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभयहरणं डाकिनी शाकिनीना नश्येद्विव्याघ्रसर्पौ हुतवः सलिले राज्यशंसस्य शून्यं सर्वानश्यन्ति दूरं विपदैति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षाण्मासं यः पठेन्नर स याति परमं स्थानं यत्प्रदेवो महेश्वर सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम् इति तीक्ष्णदंष्ट्रकालभैरव अष्टकम्। श्रीभैरव उवाच देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवम् म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महावायुजलेषु च शृङ्गिमकरवज्रेषु ज्वरादिव्याधिवह्निषु श्रीदेव्युवाच कथयामि शृणु प्राज्ञभटोऽस्तु कवचं शुभम् गोपनीयं प्रयत्नेन मातृजारोपमं यथा तस्य ध्यानं त्रिधा प्रोक्तं सात्विकादिप्रभेदतः सात्विकं राजसं चैव तामसं देव तच्छृणु ध्यानं वन्दे बालं स्फटिकसदृशं कुण्डलोद्भासि वक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराद्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गौ दधानम् उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गरागस्रजं स्मेरास्यं वरदं कपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणशतं शीतांशुचूडोज्ज्वलं बन्धूकारुणवाससं भयहरं देवं सदा भावये ध्यायेन्नीलाद्रिकान्तं शशिशकलधरं मुण्डमालं महेशं दिग्वस्त्रं पिङ्गकेशं डमरुमधसृणिं खड्गशूलाभयानि नागं घण्टां कपालं करसरसिरुहैर्विभ्रतं भीमदंष्ट्रं सर्पाकल्पं त्रिनेत्रं मणिमयविलसत्किङ्किणीनूपुराद्यम् अस्य वटुकभैरवकवचस्य महाकालऋषिरनुष्टुप् छन्दः श्रीवटुकभैरवो देवतापं बीजं ह्रीं शक्तिरापदुद्धारणायेति
कीलकं मम सर्वाभीष्टसिद्ध्यर्थे विनियोगः कवचम् ॐ शिरो मे भैरवः पातु ललाटं भीषणस्तथा नेत्रे च भूतहननः सारमेयानुगो भ्रुवौ भूतनाथश्च मे कर्णौ कपोलौ प्रेतवाहनः नासापुटौ तथोष्ठौ च भस्माङ्गः सर्वभूषणः भीषणास्यो ममास्यं च शक्तिहस्तो गलं मम स्कन्धौ दैत्यरिपुः पातु बाहु अतुलविक्रमः पाणि कपालिने पातु मुण्डमालाधरो हृदं वक्षस्थलं तथा शान्तः कामचारी स्तरं मम उदरं च समेतुष्टः क्षेत्रेश पार्श्वतस्तथा क्षेत्रपालपृष्ठदेशं क्षेत्राख्यो नाभितस्तथा कटिं पापौघनाशश्च वटुको लिङ्गदेशकम् उदं रक्षाकरः पातु ऊरू रक्षाकरः सदा जानू च घुर्घुरारावो जङ्घे रक्षतु रक्तपः गुल्फौ च पादुका सिद्धः पादपृष्ठं सुरेश्वरः आपादमस्तकं चैव आपदुद्धारणस्तथा सहस्रारे महापद्मे कर्पूरधवलो गुरुः पातु मां गटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मे दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु मामुन्मत्तस्तु पश्चिमे वायव्यां मे कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातुत्तरस्यां दिशि सर्वदा संहार भैरवः पातु दिश्यैशान्यं महेश्वरः ऊर्ध्वे पातु विधाता वै पाताले नन्दिको विभु सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदे प्रीतो प्रीतो रडे घोरे क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजम् छायामार्ताण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहार वर्णाञ्जनमे चकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्रं नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय कुराय शुद्धबुद्धिप्रदायने येभिर्नामभिः स्तौति तस्य तुष्टा भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां च कारयेत्
शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां चकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां चकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते शनिपूजां सकारये शनिध्यानं प्रवक्ष्यामि प्राणिपीडोपशान्तये शन्यारिष्टे तु सम्प्राप्ते ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसङ्घविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा विभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषणा ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां